ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः। तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टा। दुर्गान् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा। ओश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय संयोः। विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यविता तनूनाम्। पृतनाजितगुम् सहमानमुग्रमग्निगम् हुवेम परमात् सधस्थात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः। प्रत्नोषि कमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि। स्वाञ्चाग्ने तनुवम् बिभ्रयस्वास्मभ्यम् च सौभगमायजस्व। गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम। नाकस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्।